सुप्रभातं भवतां सर्वेषां स्वागतम्। इदानीं संक्षेपरामायणं प्रथमसर्गः भवन्तः प्रायः सर्वे भवन्तः पठन्तः एव अत्र सन्ति इति मन्ये। अस्तु, बालकाण्डं प्रथमसर्गः। तत्र अथ आदिकवेः वाल्मीकेः नारदं प्रति कोऽन्वस्मिन् लोके गुणवान् वीर्यवान् इत्यादि प्रश्नः। तस्य उत्तररूपेण संक्षेपतः नारदकृतं रामचरितवर्णनं तच्छ्रवणफलकथनं च वर्तते। प्रथमसर्गे मङ्गलश्लोकेन आरम्भः। ॐ सहनाववतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहैः। ॐ शान्तिः शान्तिः शान्तिः। ॐ श्री गणेशाय नमः। ॐ श्री सरस्वत्यै नमः। ॐ श्री गुरुभ्यो नमः। रामं रामानुजं सीतां भरतं भरतानुजं सुग्रीवं वायुसूनं च प्रणमामि पुनः पुनः। श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनाम वरानने। सुप्रभाता निशा राम पूर्वा संध्या प्रवर्तते उत्तिष्ठोत्तिष्ठ भद्रं ते गमनायाभिरोचया। कौसल्या सुप्रजा राम पूर्वा संध्या प्रवर्तते उत्तिष्ठ नरशार्दूल कर्तव्यं दैवमानिकम्। उत्तिष्ठोत्तिष्ठ गोविन्द उत्तिष्ठ गरुडध्वज उत्तिष्ठ कमलाकान्त त्रैलोक्यं मङ्गलं कुरु। अकर्दममिदं तीर्थं भरद्वाज निशामया रमणीयं प्रसन्नाम्बु सन्मनुष्यमनो यथा। मा निषाद प्रतिष्ठां तुमगमः शाश्वती समाः यत्क्रौञ्च मिथुनादेकम् अवधीहि काममोहितं। न ते वागानृता काव्ये काचिदत्र भविष्यति कुरु रामकथां पुण्यां श्लोकबद्धां मनोरमां। स्थास्यन्ति गिरयस्यावत् सरितश्च महीतले रामायणकथा तावत् लोकेषु प्रचरिष्यति। रामस्य च कथा यावत् त्वत्कृता प्रचरिष्यति तावदूर्ध्वमदश्च त्वं मल्लोकेषु निवत्स्यसि। सूर्यस्यापि भवेत् सूर्यो यज्ञैरग्निः प्रभोः प्रभुः श्रिया श्रीश्च भवेदग्र्या कीर्त्या कीर्तिः क्षमा क्षमा। दैवतं दैवतानां च भूतानां भूतसत्तमः तस्य के ह्यगुणाद्देवि वने वाप्यथवा पुरे। पठामः बालकाण्डं प्रथमसर्गः। तर्हि भवन्तः अपि कृपया प्रथमश्लोककारणात् भवन्तः अपि कृपया अनुवदन्तु। तपस्वाध्यायनिरतं तपस्वी वाग्विदाम्बरं नारदं परिपप्रच्छ वाल्मीकिर्मुनिपुङ्गवम्। तपस्वाध्यायनिरतं कुत्र अस्ति महोदय? तपस्वी अत्र क्षम्यतां। तपस्वाध्यायनिरतं तपस्वी वाग्विदाम्बरं नारदं परिपप्रच्छ वाल्मीकिर्मुनिपुङ्गवम्। तपस्वाध्यायनिरतं तपस्वी वाग्विदाम्बरं नारदं परिपप्रच्छ वाल्मीकिर्मुनिपुङ्गवम्। तपस्वाध्यायनिरतं तपस्वी वाग्विदाम्बरं नारदं परिपृच्छ वाल्मीकिर्मुनिपुङ्गवम्। स्पष्टं तर्हि अत्र कः परिपप्रच्छ इति क्रियापदं किल। परिपृच्छति कः परिपृच्छति? वाल्मीकिः परिपृच्छति किल। वाल्मीकिः परिपृच्छति। वाल्मीकिः कं परिपृच्छति? नारदं परिपृच्छति। वाल्मीकिः नारदं परिपृच्छति। इदानीं वयम् अत्र कीदृशवाल्मीकिः, वाल्मीकेः प्रशंसा कथं क्रियते श्लोके इति परिशीलयामः। पुनश्च नारदस्य अपि प्रशंसा कथं क्रियते अस्मिन् श्लोके इति पश्यामः। वस्तुतः
वाल्मीकिः नारदं परिपृच्छति तावदेव वर्तते अर्थः। परन्तु वाल्मीकिः तु सामान्यः न, नारदः अपि सामान्यः इति कृत्वा इदानीं कीदृशः वाल्मीकिः कीदृशं नारदं परिपृच्छति इति वयं परिशीलयामः। कीदृशः वाल्मीकिः कीदृशं नारदं परिपृच्छति स्म इति परिशीलयामः। तपस्वी एव वाल्मीकेः प्रशंसा वर्तते अत्र। एकमेव क्रियापदम् इति मन्ये। वाल्मीकिः तपस्वी, तपस्वी नाम तपोयुक्ता, तपोधनः इति। निरन्तरं यः तपसि निरन्तरं यः रमते, पुनः तपः इत्युक्ते भवन्तः जानन्ति, भवन्तः प्रायः विवेक महोदय जानीयात्। विवेक महोदय तपः साधना। साधना। उदाहरणं अन्तरङ्गे आत्मनि ध्यानं करोति इति तपः। यथा अस्माकं शङ्कराचार्यस्य पुस्तकमपि वर्तते किल, तत्रापि शम दम इत्यादि आसीत्, षड्सम्पत्ति। तत् एकवारं कश्चित् स्मरति तत् षट्सम्पत्ति? शम दम तितिक्षा उपरति समाधानं श्रद्धा। सम्यक्। तत्रापि शम दम इत्यनयोः जितेन्द्रियः यः भवति, पुनः अन्तःकरणे मनसः अपि यः निरुद्धं करोति आत्मनि, महोदय उक्तवान्, तत् सामान्यं नास्ति। जितेन्द्रियः सामान्यं नास्ति। इन्द्रियाणि अस्मान् लोके पुनः पुनः कर्षति किल इन्द्रियाणि। ततोपि ऊर्ध्वं गच्छामः चेत् तत्र निर्मलम् आत्मस्वरूपं तत्र सर्वदा दृश्यते इति विवेक महोदय अपि इदानीं किञ्चित् निर्दिष्टवान् अपि। अतः तपस्वी इत्युक्ते सामान्यं किमपि नास्ति अत्र। तपः आत्मनि रतः तपस्वी सः वाल्मीकिः इति वर्तते। इदानीं वाल्मीकेः प्रशंसा वयम् अवगच्छामः। इदानीं नारदः कीदृशः इति परिशीलयामः। सः अपि तपस्वाध्यायनिरतः, सः अपि नारदः अपि तपस्वाध्यायनिरतः सर्वदा। तर्हि सः एव अवगच्छति वाल्मीकिः किं पृच्छति इति, सः एव अवगच्छति। यतोहि जनद्वयम् अपि तपस्वाध्याये निरतौ द्वौ एतौ। इदानीं वाग्विदां वरः अस्ति नारदः। वाग्विदां वरः, वाग्विदां नाम वचन वित्, वाक् वित्। वित् इत्युक्ते ज्ञानवान्, जानाति। वाक् वित् इत्युक्ते वचन, किं वक्तव्यं किं न वक्तव्यं, किं वदामश्चेत् अर्थः कथं प्राप्यते, वाग् अर्थः किल, पदं पदस्य अर्थः, पदार्थः। तादृशविवेकः न्यायशास्त्रे अपि भवति किल। शाब्दबोध इति तत्रापि प्रक्रिया भवति। एवं तादृश ज्ञानवान् तदेव न, बहवः पण्डिताः वाग्विदः एव, परन्तु तेषामपि श्रेष्ठः वाक्वित् इत्युक्ते, वाग्विदाम् इत्युक्ते पण्डितानां, बहूनां तादृशानां पण्डितानामपि श्रेष्ठः वरः सः नारदः। एवं वाग्विदां वरं नारदं
पुनश्च कीदृश नारदः इत्युक्ते मुनिपुङ्गवः, नाम मुनीनां श्रेष्ठः, मननशीलः मुनिः, मौनव्रतः मुनिः। एवमस्ति, अत्र नारदस्य अतीव प्रशंसा एवमस्ति। अत्र तस्य वचनानि तु नारदस्य सर्वदा विश्वतोमुखं भवति, अस्माकमपि ज्ञानप्रदायं भवति। अस्माकं नारदस्य वचनानि सर्वदा अस्मत् सदृशानां छात्राणां भक्तानाम् अपि नारदः परमगुरुः अस्ति। सः अपि यतोहि तस्य वाल्मीकेः वा वसिष्ठस्य वा पुनः व्यासस्य वा बहु साहाय्यं कृतवान् रामायण महाभारत एतानि लेखने। परन्तु कुत्रापि नारदः क्रेडिट् न स्वीकरोति। एवं सर्वं कार्यं करोति परन्तु क्रेडिट् न स्वीकरोति सः। Instead of taking credit, he takes ninda. Everybody tells he is kalahapriya, right? So that's the greatness of Narada. Very few students kechana eva jananti Naradah paramaguruhu naram dadati iti Naradah. Naram ityukte jnanam iti api artha asti. Naram dadati iti Naradah, jnanam dadati. अस्माकं सर्वेषाम् अपि ज्ञानदाता सः नारदः इति अस्माकम् अन्तरङ्गे अपि यदा यदा ज्ञानं वयं प्राप्नुमः तदा तदा नारदः एव तत्र स्थित्वा गुरुरूपेण अस्माकं बोधयति इति केवलं केचन भक्ताः एव जानन्ति। तत् रहस्यमेव तत्। परन्तु सः तूष्णीं सर्वेषां कल्याणं कृत्वा गच्छति, वैकुण्ठं गच्छति। एवं वाल्मीकिः तपस्वी तपस्वाध्यायनिरतं नारदं वाग्विदां श्रेष्ठं नारदं मुनिपुङ्गवं श्रेष्ठं नारदं परिपृच्छति। किं परिपृच्छति? परिपृच्छति नाम कुतूहलेन पृच्छति, बहुवारं पृच्छति। ज्ञातुमहं कथञ्चित् ज्ञातुमहम् इदानीमेव ज्ञातुम् इच्छामि इति वदतु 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 इति वयं बहु उत्साहेन कौतूहलेन इति वदामः किल। यदा बालः मातरं वदति, इदानीं वदतु वदतु किम् एतत् इति बहुवारं वदति किल। ज्ञातुमपि बहु दार्ढ्यं भवति, मनोदार्ढ्यं भवति। यावत् अहं जानामि तावत् अहं न त्यजामि भवन्तम् इति तादृश परिपृच्छति स्म। इत्युक्ते तत्र किञ्चित् रहस्यं वर्तते इति अर्थः अस्ति। तर्हि प्रथमप्रश्नः, अत्र 16 गुणाः भवन्ति। 16 गुणयुक्तः जनः कश्चित् वर्तते वा इति भवन्तः जानन्ति एव। परिपृच्छति नाम तत्रैव परं कौतूहलं। यदा यदा परं कौतूहलं भवति तदा परिप्रश्नः भवति। इत्युक्ते अतीव कौतूहलं यत्र भवति तत्र कथं पृच्छति जनः, बहुवारं पृच्छति, प्रातःकाले पृच्छति, मध्याह्ने पृच्छति, सायङ्काले पृच्छति, वामपार्श्वे पृच्छति, दक्षिणपार्श्वे आगत्य पृच्छति, पुरतः पृष्ठतः सर्वत्र प्रदक्षिणं कृत्वा पृच्छति, एवं परिपृच्छति। अस्तु, अग्रिमश्लोकम्। कोऽन्वस्मिन् साम्प्रतं लोके गुणवान् कश्च वीर्यवान् धर्मज्ञश्च कृतज्ञश्च सत्यवाक्यो दृढव्रतः चारित्रेण च को युक्तः सर्वभूतेषु को हितः विद्वान् कः समर्थश्च कश्चैकप्रियदर्शनः आत्मवान् को जितक्रोधो द्युतिमान् को न सूयकः कस्य बिभ्यति देवाश्च जातरोषस्य संयुगे एतदिच्छाम्यहं श्रोतुं परं कौतूहलं हि मे महर्षे त्वं समर्थोऽसि ज्ञातुमेवं विधं नरम्। श्लोकत्रयं पठामः, यदि शक्यते भवन्तः अनुवदन्तु। कोऽन्वस्मिन् साम्प्रतं लोके गुणवान् कश्च वीर्यवान्। कोऽन्वस्मिन् साम्प्रतं लोके गुणवान् धर्मज्ञश्च कृतज्ञश्च सत्यवाक्यो दृढव्रतः धर्मज्ञश्च कृतज्ञश्च सत्यवाक्यो दृढव्रतः चारित्रेण च को युक्तः
सर्वभूतेषु को हितः चारित्रेण च को युक्तः सर्वभूतेषु को हितः विद्वान् कः कः समर्थः च कश्च एकप्रियदर्शनः विद्वान् कः समर्थश्च कश्चैकप्रियदर्शनः आत्मवान् कः जितक्रोधः द्युतिमान् कः अनसूयकः आत्मवान् को चित्तक्रोधो द्युतिमान् को न सूयकः कस्य बिभ्यति देवाश्च जातरोषस्य संयुगे कस्य बिभ्यति देवाश्च जातरोष संयुगे एवं श्लोकत्रयम् एवम् अस्ति कोऽन्वस्मिन् साम्प्रतं लोके गुणवान् कश्च वीर्यवान् धर्मज्ञश्च कृतज्ञश्च सत्यवाक्यो दृढव्रतः चारित्रेण च को युक्तः सर्वभूतेषु को हितः विद्वान् कः समर्थश्च कश्चैकप्रियदर्शनः आत्मवान् को जितक्रोधो द्युतिमान् को न सूयकः कस्य बिभ्यति देवाश्च जातरोषस्य संयुगे। इदानीं कथम् एते षोडशगुणाः इति वयं परिशीलयामः। इदानीं अस्मिन् लोके इदानीम् इत्युक्ते इदमिदानीं सर्वेषु कालेषु आत्मस्वरूपं सर्वेषु कालेषु अपि वर्तते किल। इदानीमपि अस्ति किल अस्माकं हृदये आत्मस्वरूपं। सः एव आत्मा रामः इति स्पष्टीकरोति नारदः अपि अग्रे। साम्प्रतं लोके इदानीं गुणवान् कः इत्युक्ते अत्र वयमेव अस्माकम् अन्तरङ्गे हृदये एव गुणवान् तिष्ठति एव किल। तदेव अत्र अग्रे स्पष्टं भविष्यति। आत्मस्वरूपमेव रामः इति। अस्तु, प्रथम षोडशगुणाः भवन्ति। तत्र प्रथमगुणः कः? गुणवान् नाम गुणयुक्तः। द्वितीयगुणः वीर्यवान्। वीर्यवान् भवन्तः जानन्ति किल। वीर्यवान् इत्युक्ते किं वदति कश्चित्? तस्य भयमेव नास्ति इति वा महोदय? सत्यं, पराक्रमः यस्य तस्य वीर्यवान्। सत्यं, सम्यक् एव। धर्मज्ञः इत्युक्ते वदन्ति भवन्तः? यः धर्मं जानाति सः धर्मज्ञः। धर्मज्ञः। कृतज्ञः जानन्ति भवन्तः? कृतज्ञः कः? किं करणीयं किं न करणीयं तस्मिन् विषये जानाति। किं कर्तव्यं किं न कर्तव्यं। पुनः स्वल्पमपि उपकार यदि करोति चेत् तस्य सर्वदा कृतज्ञता भावमपि भवति। केचन किं कुर्वन्ति, अतीव सहायं करोति चेत् एकं दोषं करोति चेत् द्वेषं पूरितं भवन्ति किल। अस्य रामस्य किम् अस्ति, बहवः दोषाः कुर्वन्ति चेत् चिन्ता नास्ति, एकमेव उपकारं करोति चेत् पर्याप्तं। तस्य अतीव प्रसन्नं भवति तस्य। सः अपि कृतज्ञता भावम् अस्ति। पुनः किं कर्तव्यं किं न कर्तव्यं तत् ज्ञानमपि कृतज्ञश्च, उभयमपि वक्तुं शक्यते। अस्तु, एवं कृतज्ञः, गुणवान्, वीर्यवान्, धर्मज्ञः, कृतज्ञः, सत्यवाक्यः। वदन्ति भवन्तः? सर्वदा सत्यम् एव वदति। विवेक महोदय, भवान् वदति समास कीदृशसमासः अस्ति तत्? कः शब्दः कृतज्ञश्च? सत्यवाक्यः। सत्यवाक्यः। सत्य असौ च वाक्यः इति सत्यवाक्यः। कर्मधारय समास। तत्र बहुव्रीहि समासः अस्ति वा? बहुव्रीहि समासः अस्ति। यस्य वाक्यः यस्य सत्यं वाक्यः सत्यं वाक्यं यस्य सः सत्यवाक्यः। यथा पीतम् अम्बरं यस्य सः पीताम्बरः। सत्यं वाक्यं तस्य सर्वदा वाक्यं तस्य सत्यमेव भवति इति सत्यं वाक्यं। इत्युक्ते वाक्यं यस्य सत्यं वाक्यं यस्य सः सत्यवाक्यं। सम्यक्। इदानीं दृढव्रतः
इति एतत् सामान्यं गुणं नास्ति किल सत्यपालनं सामान्यं नास्ति किल तत् सत्यं हितम् उभयमपि कर्तुं बहु दुष्करम् अस्ति वचनेषु अपि अस्माकं मित्रसमूहे वयमपि मिलित्वा एकत्र तिष्ठामश्चेत् सत्यमपि वक्तुं हितमपि वक्तुं बहु न्यूनं भवति वाक्यानि तादृशानि अस्तु अग्रे दृढव्रतः इत्युक्ते किम् बहुविशमपि सम्यक् दृढं व्रतं यस्य सः अर्थः कः दृढं व्रतं यथा वदति तथैव करोति वा महोदय क्लेशाः आगच्छन्ति चेदपि तदेव करोति हा कार्यसङ्कल्पम् अथवा वचन प्रतिज्ञा उभयमपि कार्यसङ्कल्पं कृत्वा तत् कदाचित् किं भवति मध्ये त्यजन्ति किल केचन कार्यं तदा व्रतं दृढः नास्ति इति मन्ये किल व्रतं दृढं नास्ति इति एव किल मध्ये त्यजन्ति कदाचित् येषां दृढव्रतः भवति ते किं कुर्वन्ति यावत् यदा प्रतिज्ञां कुर्वन्ति प्रतिशृण्वन्ति ते दृढव्रताः इति तेषां हस्ते कार्यसाधनं सर्वदा भवति इति अर्थः अस्ति यद्यपि तत् लङ्कां गत्वा तादृशकार्यमपि अस्ति चेत् कुर्वन्ति एव इति अर्थः अस्ति तदपि सामान्यं नास्ति लङ्कां गत्वा रावणं हत्वा आगमनं तत् सामान्यकर्म नास्ति एवं भवन्तः श्रुतवन्तः तत् परशुरामस्य धनुः वैष्णवधनुः कथं तत् सामान्यकार्यं नास्ति दृढव्रतः किं भवन्ति ते सर्वदा वीर्यवान् एव अधिकं वीर्यवन्तः एव भवन्ति दृढव्रतः यतोहि तेषां दार्ढ्यं भवति इत्युक्ते अधिकं बलं तेषां भवति एवं दृढव्रतः एतावत् पर्यन्तं कति गुणाः अभवन् एकं द्वे त्रीणि चत्वारि पञ्च षड् एतावत् पर्यन्तं षड् गुणाः इदानीं सप्तमगुणः कः इति परिशीलयामः चारित्रेण युक्तः कः अस्ति इति प्रश्नः चारित्रेण युक्तः भवन्तः वदन्ति चारित्रेण युक्तः इत्युक्ते किम् चारित्रेण युक्तः चारित्रेण युक्तः वा यस्य उत्तमं चारित्र्यमस्ति सः आचरणविषये अस्ति अत्र चारित्रम् इत्युक्ते आचरणं यदा विवेक महोदय अपि इदानीं सः अपि आचार्यः इव सः अपि साधनं करोति तत्रापि प्रथमम् आचार्यः किं करोति बोधनात् पूर्वं स्वस्य आचरणं सम्यक् करोति किल तदनन्तरमेव अन्यान् बोधयति किल तदेव अत्र चारित्रेण युक्तः सम्यक् आचरः यस्य अस्ति सः एव चारित्रं प्राप्नोति तेन चारित्रेण युक्तः भवति जनः चारित्रेण एवं सप्तमगुणः इदानीं सर्वभूतेषु हितः इत्युक्ते अर्थः कः सर्वभूतेषु हितः करुणा एव मैत्री करुणा सर्वेषां भूतानां हितः इच्छति और हितं करोति हितः इच्छति हितः इत्युक्ते तेषां मङ्गलम् इच्छति तेषां किं तेषां मङ्गलकरं भवति तेषां रक्षणं किं तेषाम् आनन्दः कः इति एवं चिन्तनं तेषां श्रेयः कः किल तेषां श्रेयः कः इति अर्जुनः अपि वदति किल यच्छ्रेयेतयोरेकं तन्मे ब्रूहि सुनिश्चितम् इति वदति किल इत्युक्ते यत् श्रेयमस्ति अहं कर्तुम् इच्छामि यत् मम अभ्युदयः अस्ति तदेव कर्तुम् इच्छामि इति जनाः चिन्तयन्ति किल
एवं सर्वदा सर्वभूतेषु हितः। एवं तेन किं भवति? घृणा, अनुकम्पा, एवम् एतादृश भवन्ति। उद्धरति। हा? केन मार्गेण उद्धरति? उत्तरति, सर्वं रक्ष, सम्यक् सम्यक्। एवं सर्वभूतेषु हितः कः इत्युक्ते सर्वेषां भूतानामपि रक्षणं करोति, हितं चिन्तयति इति अर्थः। कदाचित् अपि तेषां हानि विषये न चिन्तयति किल। यः हितं न चिन्तयति सः किं करोति? कथमहं हानिं करोमि, कथमहं द्वेषभावः, हानिभावः एतत् सर्वं न भवति। हितं यदा चिन्तयति मित्रमपि तथैव करोति किल, मित्रस्य हितमेव चिन्तयति किल। एवम् इत्युक्ते सर्वभूतानां मित्रम् एव अर्थः अस्ति अत्र। पञ्चम अध्याये अन्तिमश्लोकः भवन्तः स्मरन्ति वा? भगवद्गीतायां भगवद्गीता पञ्चम अध्याये स्मरन्ति भवन्तः? अन्तिमश्लोकः पञ्चम अध्याये तत्रापि अस्ति सर्वभूतेषां मित्रम् इति पण्डितः इति अस्ति। तत्र पञ्चम अध्याये पुनः षष्ठ अध्याये किं भवति? सुहृदं सर्वभूतानां सुहृदं सर्वभूतानां ज्ञात्वा मां शान्तिमृच्छति। तदेव अस्ति, तत्रैव अस्ति। सुहृदं सर्वभूतानाम् इत्युक्ते तत्र सुहृत्, सर्वभूतानां सुहृत् अस्मि इति भगवान् कृष्णः अपि वदति किल तत्र। इत्युक्ते सुहृत् इत्युक्ते किं? मित्रम् इव किल। भोक्तारं यज्ञतपसां सर्वलोकमहेश्वरं सुहृदं सर्वभूतानां ज्ञात्वा मां शान्तिमुच्यते। एवं जानाति चेत् सर्वभूतेषु हितः इत्युक्ते सर्वभूतानां सुहृत् मित्रं रामः अस्ति, आत्मस्वरूपम् अस्माकमेव आत्मा तथा अस्ति इति यदि जानीमः तदा किं भवति? पञ्चम अध्याये अन्तिमश्लोके अस्ति सुहृदं सर्वभूतानां ज्ञात्वा मां शान्तिं पृच्छति। एवं वयमपि जानीमः, ओ सर्वभूतानां सुहृत्, सर्वभूतेषु हितः एषः इति वयं जानीमः चेत् अस्माकमपि परां शान्तिं वयमपि प्राप्नुमः इति। अस्तु, एतदपि स्पष्टमस्ति। इदानीं कथमः गुणः एतत्? इदानीं पश्यतु, अष्टमः गुणः किल एतत्, किल अष्टमः गुणः किल एतत् सर्वभूतेषु हितः। इदानीम् अग्रे विद्वान् कः इति अस्ति। विद्वान् इत्युक्ते वदन्तु भवन्तः। यः सर्वं जानाति। सर्वं नास्ति। कथमस्ति सर्वमिति? कथमस्ति? अस्तु, भवती किञ्चित् शृणोतु कृपया। विद्वान् इत्युक्ते ज्ञानवान् इति अस्ति किल। विद्वान् ज्ञानवान्। अस्तु, समर्थः इत्युक्ते वदन्तु। कार्यसमर्थता अस्ति। इत्युक्ते सामर्थ्यम् अस्ति। सामर्थ्यं कार्यनिर्वहणे तस्य सामर्थ्यम् आवश्यकं किल। ह्यः अहं मोदी महोदयस्य सम्भाषणं श्रुतवान्। ह्यः सः अपि वदति, एकं श्लोकं वदति, तस्य हिन्दी भाषणे एकं श्लोकं वदति, सामर्थ्यमूलं स्वातन्त्र्यम् इति वदति। स्वातन्त्र्यं नाम सामर्थ्यमेव इति वदति सः। सर्वेषामपि प्रेरणां ददाति। इत्युक्ते विभूतिः वैभवं सर्वदा कृषि
अतीव प्रयत्नेन वैभवं भवति, विभूति भवति देशस्य इति सर्वे अपि प्रयत्नशीलाः भवन्तु इति सः सम्भाषणम् आसीत् ह्यः। बहु सम्यक् आसीत् तत्। तत्रापि सामर्थ्यमूलं स्वातन्त्र्यं। स्वातन्त्र्यं सामान्यतया न लभते, सामर्थ्यः एव प्राप्तुं शक्नोति, एवमस्ति। कार्यनिर्वहणे समर्थः एव कार्यसिद्धिं प्रापयति किल, तदपि समर्थः। अस्तु, तर्हि एतावत् पर्यन्तं कति गुणाः? 10 गुणाः इति मन्ये। 10मः गुणः समर्थः। एकप्रियदर्शनः। कः च एकप्रियदर्शनः? एकप्रियदर्शनः इत्युक्ते किम्? सुजित महोदय, एकप्रियदर्शनः। सर्वत्र एकमेव पश्यति। न न न न न न सर्वेषां प्रियम् अस्ति। सर्वेषां प्रिय। न श्रूयते, सुजित इज नॉट स्पीकिंग। यः सर्वेषां प्रियम् एव पश्यति। हाँ, कृपया पुनः वदतु। प्रियदर्शनः इत्यस्य अर्थः कः? वदतु महोदय। यः सर्वेषां प्रियमेव पश्यति। संतोषं जनयति। यस्य दर्शनं प्रियं सर्वेषां प्रियम् अस्ति। यस्य सन्तोषजनकं भवति, सन्तोष वर्धनं भवति। दर्शनेनैव अस्माकं सन्तोषवर्धनं भवति, अस्मासु अपि। इत्युक्ते द्वेषरहितभावः भवति, केवलम् आनन्दः एव भवति किल। कदाचित् पूर्णचन्द्रं पश्यामश्चेत् तत्र कारणं न भवति, केवलं निर्मलं भवति किल, शुद्धं निर्मलं। रुजुत्वम्, अर्जुनस्य अपि शीलं तथैव भवति, रुजुत्वं भवति, तत्र कपटत्वं न भवति अर्जुनस्य अपि। यत्र कपटत्वं न भवति, रुजुस्वभावः भवति, तत्र किं भवति, अर्जुनं पश्यामश्चेत् अपि तथैव भवति, अतीव प्रियं भवति तस्य दर्शनेन। एवं तादृश उत्तमोत्तमगुणाः यत्र भवति, रुजुत्वं, कपटरहित्वं, आनन्दस्वरूपं, पुनः निर्मलं, किञ्चिदपि अशुद्धं न भवति, विकारं न भवति मुखे अपि। यदि पीडयामश्चेत् अपि विस्मयं स्मयमेव भवति तदा इति। तादृश सहनं भवति, सर्वदा सर्वेषां हितं चिन्तयति चेत् मुखे अपि प्रकाशः भवति। एवं एकप्रियदर्शनः इत्युक्ते केवलं दर्शनेन एव आनन्दः भवति अस्माकं। केचन भवन्ति तथा। वयं स्पीकर्स् अपि वयं यदा यदा पश्यामः, कश्चित् सर्वदा एवं भवति, ओहो दर्शनेन एव आनन्दः भवति। एवम् एकप्रियदर्शनः। तर्हि तत् 11मः गुणः किल, 11तमः गुणः इति। आत्मवान्। आत्मवान् इत्युक्ते वदन्तु। अत्र विवेक महोदय, सुजित महोदय उभौ अपि वक्तुं शक्नुवन्ति। आत्मवान् संयमः अस्ति। आत्मवान् इति आत्मज्ञानम् अस्ति मनसि। सम्यक्। यस्य स्वस्य विषये ज्ञानमस्ति, सम्यक् ज्ञानमस्ति। सम्यक् सम्यक्, सर्वं सम्यक्। पुनः अहं चिन्तयामि षष्ठः अध्यायः अस्ति किल अस्माकं भगवद्गीतायां। तत्र सर्वभूतस्थमात्मानं सर्वभूतानि चात्मनि ईक्षते योगो युक्तात्मा सर्वत्र समदर्शनः यो मां पश्यति सर्वत्र सर्वं च मे पश्यति तस्य अहं न प्रणश्यामि स च मे न प्रणश्यति इति भवन्तः श्रुतवन्तः किल। आम् महोदय, प्रसिद्धश्लोकः। सर्वभूतस्थम् आत्मानं मन्यते। सर्वभूतस्थम् आत्मानं सर्वभूतानि च आत्मनि।
मम आत्मा अपि सर्वेषु भूतेषु वर्तते इति ज्ञानं, पुनः सर्वाणि भूतानि अपि मयि वर्तते इति आत्मवान् तथैव भवति किल। सर्वभूतस्थम् आत्मानं सर्वभूतानि च आत्मनि ईक्षते योगयुक्तात्मा, एवं योगयुक्तात्मा भवति सर्वदा। यो मां पश्यति सर्वत्र, सर्वत्र पश्यति आत्मानं। यो मां पश्यति सर्वत्र, सर्वं च मे पश्यति, सर्वमपि आत्मनि पश्यति, सर्वम् आत्मनि पश्यति। एवं तदा किं भवति, आत्मवान् भवति, धैर्यमपि भवति तस्य किल। इत्युक्ते पश्यतु तादृशज्ञानेन कियत् धैर्यं भवति इति पश्यतु। एवम् आत्मवान् इति अस्ति। पुनः जितक्रोधः, एतत्तु बहु सुलभम् अस्ति। सुनीता महोदय, भवती वदति जितक्रोधः। अथवा श्रीधर महोदय भवान् वदतु। क्रोधं जितवान् इति महोदय। कदाचित् कोपं न आगच्छति, सर्वदा समतोलनस्थितेः तिष्ठति। सम्यक् सम्यक्। जितः क्रोधः यस्य सः, क्रोधः जितः। इदानीं केचन वदन्ति क्रोधं यत्र आवश्यकं तत्र प्रयोगं कुर्वन्ति। ज्ञानवन्तः सर्वदा यत्र आवश्यकं तत्र क्रोधं प्रयुञ्जते, क्रोधस्य प्रयोगं करोति। इदानीं बालः असमीचीनं कार्यं करोति चेत् किञ्चित् क्रोधप्रयोगं कृत्वा पुनः जितेन्द्रियः भवति। स पिता वा माता वा तथा कुर्वन्ति। क्रोधे वशः न भवति। इदानीं पश्यतु, यदा माता वा पिता वा किं कुर्वन्ति, बालः किमपि असमीचीनं कार्यं कुर्वन्ति चेत् तेषां क्रोधम् उपयोगं कुर्वन्ति किल, टूल् इव, करणमिव उपयोगं कुर्वन्ति किल क्रोधं। परन्तु तदा किं भवति, क्रोधः वशे भवति, अस्माकं वशे भवति। When we use the anger as a tool, then krodha will be in our control, is it not? But for some people, they are under the control of krodha. They don't know what they are doing. So, अत्र प्रश्नः अस्ति, क्रोधः अस्माकं वशे अस्ति वा, वयं क्रोधस्य वशे स्मः वा इति प्रश्नः। अहं क्रोधस्य वशे अस्मि वा, तेन अहं क्षिप्तचित्तः, यत्र क्रोधः मां नयति तत्र गच्छामि अहम्। उन्मत्तः एव, पागल एव गच्छामि। परन्तु यस्य क्रोधः वशे भवति सः जितक्रोधः भवति। सर्वदा क्रोधः किमपि न करोति तस्य। पुनः भगवद्गीतायां कामक्रोधः लोभः इति नरकस्य द्वारत्रयम् इति उक्तं किल, 16 अध्याये तदपि अस्ति। एवं क्रोधः यत्र आवश्यकं, युद्धे आवश्यकं भवति क्रोधः। धर्म संरक्षण समयेषु क्रोधः आवश्यकं भवति, एवम् अस्ति। परन्तु सामान्यतया क्रोधः वशे भवेत् इति अर्थः अस्ति। एवं जितक्रोधः। इदानीं द्युतिमान्, एतावत् पर्यन्तं जितक्रोधः पर्यन्तं कति गुणाः आसन्, गणनं कुर्वन्ति कश्चित्? गुणवान् प्रथमं, वीर्यवान् द्वितीयं, धर्मज्ञ तृतीयं, कृतज्ञ चतुर्थं, सत्यवाक्य पंचमः, पंचदश त्रयोदश, षष्ठः सप्तमः चारित्र्येण युक्तः, अष्टमः सर्वभूतेषु हितः, नवमः विद्वान् समर्थः, दशमः एकप्रियदर्शन एकादशः, आत्मवान् द्वादशः, जितक्रोधः त्रयोदशतमः गुणः। इदानीं द्युतिमान् चतुर्दशतमः किल, द्युतिमान्। तर्हि द्युतिमान् इति कृपया वदन्तु। द्युतिमान् चतुर्दशगुणः। यस्य तेजः अस्ति, वैभवम् अस्ति, प्रकाशः, तेजः, वैभवः, कान्तिः,
प्रभाकरः इति सूर्यस्य अपि प्रभाकरः इति वदामः किल एवं द्युतिमान् सामान्यं नास्ति द्युतिमान् सर्वदा न केवलं आनन्दस्वरूपस्य कान्तिः पुनः स्वस्यापि कान्तिः भवति एवं प्रसिद्धं भवति सः जनः प्रसिद्धः भवति लोके अपि उत्तमोत्तम प्रभा इति अर्थः अस्ति द्युतिमान् नाम अस्तु सम्यक् अनसूयकः वदन्ति भवन्तः अनसूयकः इदानीं 15तमः गुणः किल अनसूयकः अनसूयकः किं तत् असूयारहितः बहु सम्यक् अस्ति असूया ईर्षा ईर्ष्यारहितः इदानीम् असूया ईर्ष्या इत्युक्ते किम् इति वदन्तु रहितः इति अहं जानामि परन्तु रहितः इति इदानीं स्पष्टं नास्ति असूया इत्युक्ते कस्यचित् किमपि प्रभावः अस्ति तत्र द्वेषः भवति वा सत्यं ईर्ष्यति नास्ति ईर्ष्यति न करोति करोति परन्तु किं तत् कीदृशभावः इति विवरणम् उदाहरणं पुनः वदतु जयन्तिलाल महोदय भवान् किं यस्य कस्यापि किञ्चित् सफलता अस्ति वा कोऽपि कुत्रचित् अपि प्रसिद्धता अस्ति तदा यः दुःखी भवति सुखी न भवति तद्दृष्ट्वा सत्यं तादृशभावः अन्येषां प्रगतिः दृष्ट्वा अन्येषां जीवने वर्धनं दृष्ट्वा न सोढुं शक्नोति असूयकः द्वेषभावं जनयति अन्तरङ्गे इत्युक्ते कस्य अन्यस्य वैभवं वर्धनं कथं भवति मम कथं न भवति मत्तः अन्यः कथम् ऊर्ध्वं गच्छति एतादृश द्वेषभावः अस्ति तत् सर्वं विकारभावः सर्वम् असूयभावः अन्येषाम् उत्तमगुणाः पश्यन्ति चेत् अत्र एकं श्लोकम् अस्ति किल गुणी च मत्सरः गुणरागी इति एकं श्लोकम् अस्ति सुभाषितमध्ये इत्युक्ते गुणीषु कदाचित् किं भवति गुणवन्तः सर्वे अपि भवन्ति परन्तु सर्वे गुणवन्तः भवन्ति चेत् अपि एतेषां सर्वेषामपि अहमेव गुणवत्तमः इति चिन्तयति तत् मात्सर्यभावम् अस्ति तत् असूयभावम् मात्सर्यभावम् अस्ति तत् परन्तु सर्वेषामपि समानतोलनम् अहमपि गुणवान् सर्वे अपि गुणवन्तः इति यः चिन्तयति सः अनसूयकः इति बहु उत्तमगुणः एतत् रामायणपठनसमये अपि तादृशचिन्तनं मास्तु इति वदन्ति भक्त्या पठनीयं रामायणम् इति वदन्ति बहवः गुरवः इत्युक्ते कश्चित् दुष्टः कश्चित् श्रेष्ठः इति पूर्वं न चिन्तनीयं मनसि उदाहरणं कदाचित् वयं किं कुर्मः मेलनात् पूर्वमेव 10 जनाः मेलिष्यन्ति इति चिन्तयन्तु उत्सवः भवति 10 जनाः मेलिष्यन्ति इति चिन्तयन्तु कश्चित् किं करोति ओ एषः आगच्छति मेलनम् ओ अहं तं न इच्छामि ओ अन्यः आगच्छति ओ अहं तम् अति इच्छामि इति पूर्वमेव चिन्तयति किल तत्सर्वम् असूय ईर्ष्याभावमेव तत्सर्वम् इत्युक्ते सर्वं निष्कास्य सर्वाणि भूतानि अपि दैवस्वरूपाणि इति यः चिन्तयति तस्य कुत्र भवति असूया जानन्ति भवन्तः सर्वे एवम् अस्ति असूया इत्युक्ते पूर्वमेव एतत् मम इष्टम् एतत् मम अनिष्टम् इष्टानिष्टम् इति कृत्वा द्वेषभावम् अनिष्टेषु इष्टेषु अतीव प्रियं भावं तेन अपि असूया ईर्ष्या भावं सर्वं भवति
तेनापि अन्येषां वर्धनं कथं मम अनिष्टम् अस्ति किल तत् कथम् एतत् न सोढुं शक्नोमि ईर्ष्या भवति मम अनिष्टम् अस्ति एवम् अस्ति एतादृश सर्वं रामायणपठने अनसूयया पठनीयम् इति अपि एकं वदन्ति सर्वे अपि यदा यदा वयं सर्वे अपि रामायणं पठामः तदा अनसूय भावेन पठामः इति अस्ति तत् कष्टं किञ्चित् साधनेन भवति परन्तु प्रथमम् अवगन्तव्यम् इति अस्ति अस्तु अनसूयकः मन्ये 15तमः गुणः इति मन्ये 15 अन्ते देवाश्च बिभ्यति युद्धे तस्य तेन तेन योद्धुं कर्तुं देवाश्च बिभ्यति बिभेति एकवचनं देवः बिभेति देवाः बिभ्यति यानिशा सर्वभूतानां यस्यां जागृति संयमी यस्यां जागृति भूतानि सा निशा पश्यते मुनि तत्रापि अस्ति किल या जागृति यस्यां जागृति संयमी यानिशा सर्वभूतानां तस्यां जागृति संयमी यस्यां जागृति भूतानि सा निशा पश्यते मुनि एवमस्ति तत्रापि अस्ति तत्रैव बिभेति बिभ्यति देवाश्च जातरोषस्य संयुगे इदानीम् अत्र वदन्तु भवन्तः कृपया देवाश्च जातरोषस्य संयुगे इत्युक्ते किं वदन्तु कृपया प्रायः सुजित् महोदय भवान् कस्य बिभ्यति देवाश्च जातरोजस्य संयुगे अस्य अर्थः वदामि वा यस्मात् देवाः अपि बिभ्यति यदा तस्य रोषः भवति तदा देवाः अपि तस्मात् बिभ्यति कस्मिन् सन्दर्भे युद्धे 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 पाण्डवाः अपि तथैव रोषपरि धर्मरक्षणे रोषाः ते भवन्ति पाण्डवाः अपि तथैव भवन्ति धर्मराजः पुनः युद्धात् बहिः ते शान्तचित्ताः भवन्ति परन्तु युद्धे तथा एवमस्ति सम्यक् उक्तं भवता एवं 16 गुणाः सन्ति इदानीं पुनः एकवारं वयम् एतत् पठामः कोऽन्वस्मिन् साम्प्रतं लोके गुणवान् कश्च वीर्यवान् धर्मज्ञश्च कृतज्ञश्च सत्यवाक्यो दृढव्रतः चारित्रेण च को युक्तः सर्वभूतेषु को हितः विद्वान् कः समर्थश्च कश्चैकप्रियदर्शनः आत्मवान् को जितक्रोधो द्युतिमान् को न सूयकः कस्य बिभ्यति देवाश्च जातरोषस्य संयुगे एवं श्लोकत्रयं वदन्तु कृपया पुनः साम्प्रतं लोके गुणवान् कश्च वीर्यवान् धर्मज्ञश्च कृतज्ञश्च सत्यवाक्यो दृढव्रतः चारित्रेण च को युक्तः सर्वभूतेषु को हितः विद्वान् कः समर्थश्च कश्चैकप्रियदर्शनः आत्मवान् को जितक्रोधो द्युतिमान् को न सूयकः कस्य बिभ्यति देवाश्च जातरोषस्य संयुगे एतदिच्छाम्यहं श्रोतुं परं कौतूहलं हि मे मम परं कौतूहलं वर्तते मम अतः एतत् इच्छाम्यहं श्रोतुम् इच्छाम्यहम् एतदहम् इच्छामि श्रोतुम् एवं वदन्ति एवं परिपृच्छन्ति जनाः यदा यदा एतत् वदन्ति मम परं कौतूहलम् अस्ति अहं श्रोतुम् इच्छामि इति चेत् परिपृच्छति इति अर्थः अस्ति महर्षे हे महर्षे हे मुने हे नारद त्वं एवं विधं ज्ञातुं समर्थः अस्ति भवान् एव समर्थः त्वं समर्थः असि समर्थः अस्ति एतदिच्छाम्यहं श्रोतुं परं कौतूहलं हि मे महर्षे त्वं समर्थोऽसि ज्ञातुम् एवं विधं नरं श्रुत्वा च एतत्
त्रिलोकज्ञः त्रिलोकज्ञः नाम नारदः त्रैलोक्यं जानाति एषः नारदः अतः सः त्रिलोकज्ञः वाल्मीकेः वचः किं श्रुत्वा वचनानि श्रुत्वा वचः नाम वचः वचसि वचांसि वचनं वाल्मीकेः वचनं श्रुत्वा नारदः वाल्मीकेः वचनं श्रुत्वा नारदः किम् उक्तवान् श्रूयताम् इति आमन्त्र्य आमन्त्र्य इत्युक्ते यदा यदा वयं वक्तुम् इच्छामः मित्रं सुहृत् किं करोति वक्तुम् इच्छति चेत् पूर्वं यथा तस्य अभिमुखीकरणं भवति अभिमुखीकरणं कृत्वा श्रूयताम् इति वदति किल एवम् आमन्त्र्य इत्युक्ते यथा वाल्मीकिः तस्य अभिमुखी भवति वाल्मीकिः अपि यदा सावधानचित्तेन श्रोतुं सः अपि सिद्धं भवति वाल्मीकिः तादृश आह्वानं करोति नारदः आमन्त्र्य इति श्रूयताम् इति आमन्त्र्य आमन्त्र्य च श्रूयताम् इति च आमन्त्र्य प्रहृष्टः वाक्यम् अब्रवीत् किमर्थं नारदः प्रहृष्टः भवति इत्युक्ते एतेषां गुणानां युक्तः आत्मस्वरूपं वक्तुमेव अतीव अस्माकं समयस्य श्रेष्ठकरं कार्यम् अस्ति अन्यत् सर्वं वृथा एव अस्माकं कार्यम् अतः उत्तमोत्तमम् एतत् वक्तुं वा चिन्तयितुं वा जीवने सार्थकतमेव भवति इति मत्वा अतीव आनन्दः भवति इत्युक्ते आत्मस्वरूपं विना अन्यत् किमपि वयं वदामः तत्सर्वं मिथ्या एव किल तत्सर्वम् अशाश्वतमेव शाश्वत नास्ति यत् चिन्तनीयं यत् वक्तव्यं यत् प्रष्टव्यं तत् पृष्टवान् एषः वाल्मीकिः इति अतीव सन्तुष्टः भवति पुनः रामस्य कथामपि चिन्तयित्वा अपि प्रहृष्टः भवति रामः इति नाम्ना एव आनन्दः जायते नारदस्यापि प्रहृष्टः वाक्यम् अब्रवीत् किं वाक्यम् अब्रवीत् इति अग्रे अस्ति बहवः दुर्लभाः च एव ये गुणाः कीर्तिताः त्वया बहवो दुर्लभाश्चैव ये त्वया कीर्तिता गुणाः मुने वक्ष्यामि अहं बुद्ध्वा ज्ञात्वा तैः गुणैः युक्तः नरः तत् श्रूयताम् इति वदति बहवो दुर्लभाश्चैव ये त्वया कीर्तिता गुणाः मुने वक्ष्याम्यहं बुद्ध्वा तैर्युक्तः श्रूयतां नरः तैर्युक्तः नरः कः श्रीरामः अहं वक्ष्यामि तत् बुद्ध्वा ज्ञात्वा अहं तत् जानामि इति वदति पूर्वं वाल्मीकि किं भवति भवान् एव समर्थः अस्ति ज्ञातुम् एवं विधं नरम् इति वदति किल इदानीं नारदः वदति आम् अहं जानामि तत् इति वदति बुद्ध्वा अहं वक्ष्यामि इति वदति समर्थोऽसि ज्ञातुम् एवं विधं नरम् इति सः वदति एषः वदति आम् अहं जानामि इति वदति पुनः तत् ज्ञात्वा अपि अहं वक्ष्यामि इति वदति तैः गुणैः युक्तः कैः गुणैः षोडश गुणैः युक्तः इति अस्ति ये एते गुणाः सुलभाः वा इति प्रश्नः अस्ति एते गुणाः द्रष्टुम् एकस्मिन् जने द्रष्टुं सर्वे गुणाः सर्वान् गुणान् एतान् द्रष्टुं शक्यते वा इति प्रश्नः तत् सामान्यं नास्ति बहवः दुर्लभाः एतत् उदाहरणं बहूनां जन्मनाम् अन्ते ज्ञानवान् प्रपद्यते
मनुष्याणां सहस्राणां कश्चित् यतति सिद्धये इति अस्ति किल, एवं बहवः दुर्लभाः इति अस्ति। तत्रापि अस्ति सप्तमाध्याये ज्ञानवान् अतीव मम प्रियः इति वदति किल, एवं ज्ञानवान् प्रियः इत्यपि विद्वान् अस्ति तत्रापि सप्तमाध्याये अस्ति तत् ज्ञानवान् प्रियः भवति इति अस्ति। एवम् अस्ति बहवः दुर्लभाश्चैव ये त्वया कीर्तिता गुणाः मुने वक्ष्याम्यहं बुद्ध्वा तैर्युक्तः श्रूयतां नरः। इदानीम् अग्रे रामस्य चरितम्। इदानीं चारित्ररूपेण यस्य चरित्रं श्रोतव्यं मन्तव्यं, तत्र चरित्रं कथारूपेण किमर्थमस्ति चेत् तत्र विस्तारेण ज्ञातुं शक्नुमः, आत्मस्वरूपमपि विस्तारेण ज्ञातुं शक्नुमः, रहस्यानि अपि भवन्ति जीवने अस्माकं कथं कथं वर्तितव्यं कर्तव्यम् इति सर्वं रामायणे अस्ति। नाम वेदेषु किं कर्तव्यं किं न कर्तव्यम् इति बहु कष्टं जनानां ज्ञातुं। जीवने अपि सुखं यथा भवन्ति जनाः अपि यथा सुखम् अनुभवन्ति, तत्र रहस्यं तत्सर्वं रामायणे स्थापितमस्ति, कथारूपेण स्थापितमस्ति। इक्ष्वाकुवंशप्रभवो रामः, इक्ष्वाकुवंशप्रभवः रामः नाम जनैः श्रुतः नियतात्मा महावीर्यः द्युतिमान् धृतिमान् वशी। इक्ष्वाकुवंशप्रभवो रामो नाम जनैः श्रुतः नियतात्मा महावीर्यो द्युतिमान् धृतिमान् वशी। बुद्धिमान् नीतिमान् वाग्मी श्रीमान् शत्रुनिबर्हणः विपुलांसो महाबाहुः कम्बुग्रीवो महाहनुः महोरस्को महेश्वासो गूढजत्रुरिन्दमः आजानुबाहुः सुशिराः सुललाटः सुविक्रमः समः समविभक्ताङ्गः स्निग्धवर्णः प्रतापवान् पीनवक्षा विशालाक्षो लक्ष्मीवान् शुभलक्षणः धर्मज्ञ सत्यसन्धश्च प्रजानां च हिते रतः यशस्वी ज्ञानसम्पन्नः शुचिः वश्यः समाधिमान् शुचिर्वश्यः समाधिमान् प्रजापतिः समश्रीमान् धाता रिपुनिषूदनः रक्षिता जीवलोकस्य धर्मस्य परिरक्षिता। एतान् पदान् वयम् इदानीं परिशीलयामः। अत्र प्रथमम् अस्ति रामः इक्ष्वाकुवंशे प्रभवः। प्रभवः इत्युक्ते भवन्तः जानन्ति वा? प्रभवः वदन्ति कश्चित्? जातः। उत्पत्तिः जातः प्रभवः। सम्यक्। इक्ष्वाकुवंशे उत्पत्तिः जातः प्रभवः। रामः नाम किं? तस्य नाम किं वदन्तु? रामः। धन्यवादः। एकवारं वदामः चेत् अस्माकं पुण्यं भवति। तस्य नाम किम्? अस्तु, एतत् सर्वैः श्रुतः एव किल इति अस्ति। अत्र वाल्मीकिः रामः इति तस्य वचनेन तस्य रोमेषु अपि आनन्दः भवति। वाल्मीकेः नारदस्य अपि तथैव, तेषां तथा भवति। तथा एव लिखितवन्तः एतत् रामायणं। अस्माकमपि तथैव भवितव्यं भवति। यत्र यत्र रामः इति वयं पदं शृण्मः, तत्र तत्र सर्वेषु रोमकूपेषु अपि आनन्दः यथा सहस्रकिरणानि सूर्यस्य यथा भवन्ति, तथा अपि अस्माकं शरीरात् सहस्रशः पुलकितं तत् आनन्दं, तत् यावत् तत् भवति तावत् रामायणकथा न सम्यक् अधीतम् इति अर्थः अस्ति। अतः वयमपि यदा यदा रामायणं पठामः तदा तदा तथैव भवितव्यं भवति अग्रे अपि।
यत्र यत्र रामः इति शब्देन एव तादृश आत्मस्वरूपम् इति ज्ञात्वा अपि तथैव भवति। अस्तु, जनैः श्रुतः नियतात्मा महावीर्यः इति अस्ति। नियतात्मा, नियतात्मा इत्युक्ते पूर्वमपि विवेक महोदय उक्तवान्, सुजित महोदय उक्तवान्, आत्मवान् नियतात्मा, आत्मनि रतः सर्वदा नियतात्मा। अस्तु, अग्रे किञ्चित् वक्तुमिच्छति नियतात्मा? अग्रे गच्छामः। अस्तु, नियतात्मा स्पष्टमस्ति। महावीर्यः समत्वं समत्वं व्यवहारे समत्वं दृष्टि अस्ति। दृष्टि सम्यक्। सर्वभूतेषु सर्वभूतस्थितम् आत्मानं सर्वभूतानि च आत्मनि। उत्तमं। महावीर्यः पंडितसमदर्शनः। सम्यक् सम्यक्। इसे आत्मना नियन्त्रणम् अस्ति। आत्मनि नियन्त्रणम् अस्ति। तेन समचित्तता भवति, सुखदुःखेषु समं भवति। यथा विवेक महोदय उक्तवान्, सर्वेषु भूतेषु समानता भवति। सम्यक् सुखदुःखे सम्यक् कृत्वा लाभालाभौ जयाजयौ एतत् सर्वं भवति। समचित्ततं भवति। योगत्वं सम उच्यते। योगत्वं समत्वं योग उच्यते। सत्यं सत्यं। तत्सर्वं नियतात्मा इति अर्थः सर्वं भवति तत्। सम्यक् चिन्तितं। महावीर्यः यस्य दृढव्रतः भवति तस्य वीर्यः अधिकः अधिकः एव भवितुम् अर्हति किल। एवं महावीर्यः भवति। हनुमान् इव तस्य आकारं वा सामर्थ्यं वा महावीर्यः भवति। अस्तु, महावीर्यः शक्तिम् अमानुषं चिन्तितुमपि न शक्नुमः तस्य शक्तिः। पुनः द्युतिमान् भवन्तः दृष्टवन्तः, प्रकाशः, तत् सर्वं वयं दृष्टवन्तः पूर्वं। धृतिमान् इत्युक्ते धृतिमान् धैर्यता, धैर्यं, सत्यं धैर्यं। वशी शम दम इत्यादि षट् सम्पत्ति यस्य भवति तस्य इन्द्रियाणि अपि वशे भवति, मनः अपि वशे भवति किल। तत्सर्वं साधनेन विवेक महोदय अपि उक्तवान् किल, वशी भवति सः। सर्वं तस्य यदा स्वस्य इन्द्रिय निग्रहं भवति सः वशी भवति। तेन अन्येषां जनानामपि वशीकर्तुं सुलभं भवति। समस्त राज्यमपि भूमि अपि वशीकर्तुं सः शक्नोति यस्य इन्द्रिय निग्रहं भवति सः। एवं वशी अस्ति। ईश्वरः इव, ईश्वरः अपि वशी एव। बुद्धिमान्, बुद्धिमान् इत्युक्ते विद्वान्, ज्ञानवान्, बुद्धिमान्। नीतिमान्, नीतिज्ञानं, तस्य नयं, नयः, राजनीतिः अथवा नीतिमान्। वाग्मी, नीतिमान् इति वर्तते। बुद्धिमान्, नीतिमान्, वाग्मी। वाग्मी इत्युक्ते किं, बहुषु विद्याः, बह्व्यः विद्याः भवन्ति किल। एवं बहूनां विद्यानां बहूनां विद्यानां तस्य कुशलता भवति। सर्वेषु शास्त्रेषु सर्वशास्त्रवित् इति वदन्ति, जानन्ति भवन्तः, सर्वशास्त्रवित् ज्ञानवान्। सर्वेषु शास्त्रेषु ज्ञानं भवति चेत् सः किं भवति, वाग्मी भवति। वाग्मी इत्युक्ते यत्र उत्तरं वक्तव्यं तत्र उत्तरं सम्यक् वदति, न्यूनं न वदति, अधिकं न वदति। शास्त्रज्ञानं यस्य भवति तस्य सर्वदा भाषणं तथैव भवति, वाग्मी भवति सः। सम्यक् वक्ता तदेव, परन्तु कथं सम्यक् वक्ता इति प्रश्नः। कथं सम्यक् वक्ता भवति, यस्य सर्वेषु शास्त्रेषु ज्ञानं भवति सः कियत् वक्तव्यम्, अधिकं न वक्तव्यं, न्यूनं न वक्तव्यं किल। वाक्यकोविदः। वाक्यकोविदः, परन्तु न्यूनं न अधिकं न, तत् मुख्यमस्ति। वाग्मी इत्युक्ते कः समर्थः भवति, सर्वेषु शास्त्रेषु
इदानीं विवेकमहोदय अपि तदैव करोति। सर्वेषु शास्त्रेषु ज्ञानं प्राप्नोमि इति सः प्रयत्नं करोति। सः अपि वाग्मी भविष्यति। श्रीमान् शत्रुनिबर्रणः। श्रीमान् इत्युक्ते विभूतिमान् किल, विभूतिमान् श्रीमान्। शत्रुनिबर्रणः, शत्रुनिबर्रणः इत्युक्ते अरिन्दमः। अरि इत्युक्ते शत्रु, अरिन्दमः, शत्रुनिबर्रणः, शत्रुघ्नः, एतादृशानि पदानि बहवः सन्ति किल। विपुलांसः, विपुलांसः शरीर तस्य विपुलं भवति अंशः, उपरि भागं ग्रीवभागम् इत्यादिकं सर्वं विशालं भवति, उन्नतं भवति इति अर्थः। महाबाहुः, बाहुद्वयमपि प्रमाणं, महाप्रमाणं भवति बाहुद्वयं। कम्बुग्रीवः, तस्य ग्रीव सौन्दर्यं, ग्रीवसौन्दर्यमेव शङ्खं यथा भवति सौन्दर्यम् अस्ति, शरीरस्य सौन्दर्यम् एतत्। महाहनुः, हनुः तस्य चिबुकं स्थाने तस्य सौन्दर्यम् अस्ति तत्र। एवम् अग्रे महोरस्कः, शरीरस्य एव सौन्दर्य, परन्तु विशाल वक्षस्थलं भवति तस्य। महोरस्कः इत्युक्ते विशाल वक्षस्थलमपि शरीरसौन्दर्यं, वीर्यस्वभावस्य रूपं तत्। महेश्वासः, महेश्वासः इषु, इषु इत्युक्ते बाणः किल। विश्वासः इत्युक्ते धनुः, महाधनुः भवति तस्य। अर्जुनस्य अपि गाण्डीवं धनुः यथा भवति, तेन योद्धुं न शक्नोति कश्चित्, यतः अग्निस्वरूपम् उद्गच्छति, ततः सर्वं नाशयति, शत्रून् अपि नाशयति इति महेश्वासः सः। ओके। गूढजत्रुः, गूढजत्रुः अत्र किं भवति, यदा वयं चित्रं पश्यामः, मिस्टर् यूनिवर्स् इति चित्रं पश्यामः किल, तत्र किं भवति, तस्य बलं शरीरस्य तत्र अस्ति, अस्ति भवन्तः जानन्ति, शरीरस्य अस्ति, अस्तिनि, अस्थिनि जानन्ति भवन्तः, जानन्ति न? तत्र अस्थि न दृश्यते। कस्य मिस्टर् यूनिवर्स् चित्रं पश्यामः चेत् तस्य केवलं तस्य व्यायामकारणात् शरीरस्य एव रूपं भवति किल, मांसं मांसं पश्यति, एवं भवति। स्नायवः एव दृश्यन्ते। तत् गूढं भवति, अस्तीनि सर्वं गूढं भवति, निगूढं भवति, अन्ते भवन्ति, उपरि न आगच्छति। तत् सामान्यरूपं न, तत् बहु परिश्रम करोति चेत् व्यायाम अधिकम् अधिकं ते वीराः महाराजाः एतत् सर्वं तेषां कार्यम् अस्ति। आबालात् तेषां शास्त्रपठनं व्यायाममेव भवति तेषाम्। एवं सुन्दररूपं तदपि, गूढजत्रुः इति सुन्दररूपम् अस्ति। पुनः अरिन्दमः इत्युक्ते अपि पुनः शत्रुनिबर्रणः, शत्रुघ्नः, शत्रूणां दमनं करोति, निबर्हनं करोति। आजानुबाहुः, बाहु पुनः महाबाहुः एव, महा यथा पूर्वं प्रमाणं, बाहुप्रमाणम् अधिकम् अस्ति। आजानुपर्यन्तं बाहु इत्युक्ते महाप्रमाणं भवति बाहु। सुशिराः, शिरः, शिरस्, सुशिरस्, सुशिरस् शब्द अत्र जयन्तीलाल महोदयस्य प्रश्नः अस्ति। अत्र सुशिराः एकवचनम् अस्ति, सुललाटः एकवचनम् अस्ति किल। जयन्तीलाल महोदय गतवर्गे अपि पृष्टवान्, शिरस्, सुशिरस् पदस्य एकवचनं कथं भवति, सुशिराः इति। अत्र अपि अस्ति उद्विग्नमनस्, तत्रापि एकवचनम्, उद्विग्नमनः अस्ति। अरिन्दमः एकवचनम्, आजानुबाहु एकवचनं, सुशिराः एकवचनं, विशेषणपदं रामस्य। सुललाटः उत्तमशिरः, सुन्दरं, सुन्दरललाटः, सर्वं शारीरसौन्दर्यं कस्थम् इति एतेन पठनेन अपि
रामः इति शब्देन एव सौन्दर्यम्, एकप्रियदर्शनम्, आनन्दम् एतत् सर्वं भवेत् इति वाल्मीकेः आनन्देन ते लिखन्ति एतत् सर्वं। बहु पुलकितहृदयेन, पुलकितस्वभावेन, आनन्देन वाल्मीकिः, नारदः एतादृशं लिखन्ति रामायणं। वयमपि तथैव अग्रे अग्रे अधिकम् अधिकं यदा वयं पठामः रामायणम्, अस्माकमपि तथैव भवति अन्तरङ्गे। सुललाटः, सुविक्रमः, समः, समविभक्ताङ्गः। समविभक्ताङ्गः इत्युक्ते सिमेट्रि। समविभक्ताङ्गः, समः, स्निग्धवर्णः। यत्र सिमेट्रि भवति तत्रापि सौन्दर्यं भवति। सिमेट्रि नास्ति चेत् सौन्दर्यं न भवति। स्निग्धवर्ण, भवन्तः यदि दर्पणे चित्रं पश्यन्ति तदा स्निग्धवर्णः, स्निग्धवर्णः जानन्ति भवन्तः, वदन्ति स्निग्धवर्णः। तैलपूर्णः अस्ति वा? स्निग्धवर्णः सुन्दरवर्णः एव। दीप्यते, प्रकाशते। वर्णः वर्णः सुन्दरः वर्णः, शरीरस्य वर्णः सुन्दरवर्णः, प्रकाशते अपि। भाति भाति। प्रकाशते अपि सम्यक् एव। वदतु वदतु विवेक महोदय, वदतु भवान् स्निग्धवर्णः किम् उक्तवान्? न, प्रकाशते इति उक्तवान्। भाति, प्रकाशते, काशते। सम्यक्, वर्णः सम्यक् सम्यक् उक्तं। वर्णात्, शरीरात् ज्योतिः प्रकाशते। सम्यक् सम्यक्। प्रतापवान्, पराक्रमवान् किल। पीनवक्षा, पीनवक्षा इत्युक्ते पुनः गूढजत्रुः इव। गूढजत्रुः यत्र अस्तीनि न दृश्यन्ते किल, तथैव पीनवक्षः, पीनवक्षा अपि वक्षस्थलः अपि अतीव प्रमाणं भवति, यत्र अस्तीनि न दृश्यते एव। पीन इत्युक्ते अतीव उत्सेकः भवति। विशालाक्षः, नेत्रसौन्दर्यमपि। लक्ष्मीवान्, एवं लक्ष्मीवान् इत्युक्ते पुनः स्निग्धवर्णः एव लक्ष्मीवान् अस्ति। तत्रापि स्निग्धवर्णं, कान्तिः, प्रभा, यथा विवेक महोदय उक्तवान् तत् सर्वं भवति। पुनः मङ्गलम् अपि। लक्ष्मी इत्युक्ते मङ्गलं करमपि। शुभलक्षणः इत्युक्ते मङ्गललक्षणः। केषाञ्चन लक्षणानि दृष्ट्वा एव वयं वक्तुं शक्नुमः एषः महाराजा भविष्यति इति वक्तुं वयं शक्नुमः किल। तथा अस्तु, अग्रे धर्मज्ञः, सत्यसन्धः। सत्यसन्धः इत्युक्ते सत्यवाक्यः, वचनं पालयति। प्रतिज्ञां करोति चेत् तत्र सन्धानं भवति, सत्यसन्धानं भवति इत्युक्ते बद्धः भवति, सत्यवाक्ये बद्धः भवति। प्रतिज्ञां करोति चेत् यावत् पर्यन्तं तत् न करोति तावत् न त्यजति। सत्यसन्धः, सत्यप्रतिज्ञः इति अपि अर्थः अस्ति। सत्यसन्धः इत्युक्ते सत्यप्रतिज्ञः, सत्यवाक्यः। एतत् बहु कष्टमस्ति एतत् कर्तुं सामान्य। यः वदति तदेव करोति। यत् वदति तत् करोति। प्रजानां च हिते रतः। प्रजानाम् अभ्युदयं, हितं किं भवति, तत्रैव समाधानचित्तता भवति तस्यैव। तस्य रतः इत्युक्ते तस्यैव समाधानचित्तेन, आनन्देन तत्रैव रमते, हिते रतः भवति। दुष्टानाम् अन्येषां द्वेषणे अथवा मरणे इत्यादिषु प्रयत्नं कुर्वन्ति दुष्टजनाः। उत्तमजनाः किं कुर्वन्ति? श्रेयस् किं, हितं किं, प्रजानाम् उत्तमप्रगतिः कः,
प्रगतिः का इति चिन्तयन्ति उत्तमजनाः। एवं सर्वेषां भूतानां सुहृत् भावः भवति। यस्य सुहृत् भावः भवति तत्र हिते एव चिन्तयति। यशस्वी यशः कीर्तिः किल, कीर्तिमान्। यशस्वी इत्युक्ते कीर्तिमान्। ज्ञानसम्पन्नः, एतदेव ज्ञानसम्पन्नः एव विद्वान्, पूर्वं वयं दृष्टवन्तः। ज्ञानसम्पन्नः, अस्माकम् एतादृशपद परिशीलनमपि अस्माकं संस्कृतसम्भाषणे सहायं करोति। विद्वान् इत्युक्ते ज्ञानसम्पन्नः। वाग्मी इत्युक्ते अपि ज्ञानसम्पन्नः एव। वाक् विदाम्बरः। शुचिः वश्यः। शुचिः इत्युक्ते किम्? शुचिः इत्युक्ते बहु उत्तमपदमस्ति एतत्। इत्युक्ते यथा अनसूयकः इति वयं दृष्टवन्तः किल, तत्र रुजुत्वात् कपटत्वरहितं भवति किल, द्वेषरहितं भवति, तेन मुखं कथं भवति, प्रियदर्शनं भवति, शुचिः भवति किल, शुद्धमनः। शुद्धमनः, बहु रुजुत्वं भवति। मुखे यदि पश्यामः, वयम् अन्वेषणं कुर्मः चेदपि कपटं कुत्रापि न दृश्यते। रुजुत्वम् अतीव शुद्धं भवति। आश्चर्यमपि भवति कथं जनः मुखात् आनन्दः एवं प्रभा इव कान्तिः इव आगच्छति, शुचिः इति भवति। यस्य अन्तर्बाह्यं शुद्धिः एव अस्ति। सिम्प्लिसिटी अपि भवति तस्य। दृष्ट्वा एव मुखे काम्प्लेक्सिटी अपि न भवति। मुखे अतीव सिम्पल् इति अपि भवति। केषाञ्चन जनाः भवन्ति, अस्मासु अपि भवति किल, ताडनं करोति चेदपि ते हसति एव। तादृशजनाः भवन्ति अस्मासु अपि। सिम्प्लिसिटी भवति तेषां, सर्वदा हास्यमेव भवति। शुचिः दुर्वचनं वदति चेत् हास्यमेव कुर्वन्ति। एवं शुचिः इति अतीव उत्तमपदमस्ति तत्। अस्तु, वश्यः। अग्रे वश्यः इति अस्ति। वश्यः इत्युक्ते किम्? वश्य इत्युक्ते अनेके अर्थाः भवन्ति। वशी इत्युक्ते ज्येष्ठ गुरवः यदा भवति तथा विनयेन प्रवर्तनं कुर्वन्ति किल, सः अपि वश्यः इति वक्तुं शक्नुमः। पुनः यदा विवेकमहोदय उक्तवान् शम दम तितिक्षा षड् सम्पत्ति प्राप्नुमः चेत् वशी भवति किल, जितेन्द्रियः भवति, तदपि वक्तुं शक्नुमः। विनयं भवति तस्य, सर्वदा पितरि गौरवभावं भवति। वसिष्ठ प्रमुख ब्राह्मणेषु गौरवभावं भवति, विनयं भवति, नमस्कारलक्षणं भवति इति वश्यः। समाधिमान्, समाधि षट् सम्पत् समाधि अस्ति, फोकस् भवति, कान्सन्ट्रेशन् भवति। तत् it's a good feature, no? The concentration and focus is important, and we all have it. So that is one of the qualities we can relate to. प्रजापति समः, ब्रह्म समः अस्ति एषः। श्रीमान् अस्ति, धाता अस्ति एषः, धाता। रिपुनिषूदनः इत्युक्ते शत्रुनिबर्हणः, रिपुनिषूदनः, शत्रुनिबर्हणः, अरिन्दमः। जीवलोकस्य रक्षिता, जीवलोकानां रक्षणं करोति, धर्मस्यापि परिरक्षणं करोति श्रीरामः एषः। अस्तु, मङ्गलश्लोकम्। ओम सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शान्तिः शान्तिः शान्तिः। हरि ओम, नमो नमः। धन्यवादः। धन्यवादः, नमो नमः। धन्यवाद महोदय। धन्यवादः महोदय, नमो नमः।